प्रसाद मुखर्जी सेतोः उपरि स्मः वयं यमुनानद्याः उपरि एव अस्ति एषः सेतुः पश्यतु कियत् सुन्दररीत्या अत्र सर्वं प्रकाशपूरितमेव अत्र एव संगमस्थानस्य कृते जनानां कृते विशेषव्यवस्था अस्ति सर्वत्र प्रकाशपूरितं भवति यत्र जनाः निवसन्ति तस्य कृते निवासव्यवस्था अपि कृतवन्तः सन्ति तत्र एव ह्यः रात्रौ अद्य प्रातःकाले वयं निवासं कृतवन्तः एतादृशं सम्यक् व्यवस्था प्रशासनः सर्वकारीयः कृतवन्तः अत्र जनानां कृते एतत् बहु सम्यक् कार्यमेव वाहनसम्मर्दः अस्ति एव 30 कोटिजनाः यदि प्रयागराजे आगच्छन्ति चेत् तत् तु भवति एव किन्तु बहु सम्यक् व्यवस्थां ते कृतवन्तः प्रसादः प्रयागराजतः चित्रीकरणम् इदानीं